नारद उवाच स्वधा पूजा विधानं च ध्यानं स्तोत्रमहामुने श्रोतुमिच्छामि यतनेन वद वेदविदां वद। नारायण उवाच ध्यानं च सवन् ब्रह्मान् वेदोक्तं सर्वमङ्गलम् सर्वं जानासि कथं ज्ञातुमिच्छसि व्यक्तये शरत्कृष्णत्रयोदश्यां मघायां स्वाग्रवासरे स्वधा सम्पूज्य यतनेन तदा स्वाद्यं समाचरेत्। स्वधां नभ्यर्चयो विप्रः स्वाद्यं कुर्यादहं मतिः न भवेत् फलपाकसत्यं स्वादस्य तत्परस्य च। ब्रह्मणो मानसी कन्यां शाश्वतसुस्थिर्यौवनां पूज्यां वै पितृदेवानां श्रद्धानां फलदां भजे। इति ध्यात्वा शिलायां वा यथवा मङ्गले घटे दद्यात् पाद्यादिकं तस्मै मूले नेति सुतो सुतम्। ॐ ह्रीं श्रीं क्लीं स्वधा देव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां परमेद्विजः। स्तोत्रं शर्मो मुनिश्रेष्ठो ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नृणां ब्रह्मणायथ कृतं पुरा। श्रीनारायण उवाच स्वधोच्चारमात्रेण ते तृष्णायि भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् स्वाद्यस्य फलमाप्नोति बलेश तत्परस्य च। श्राद्धकाले स्वधा स्तोत्रं यः स्मरोति समाहितः स लभते स्वाद्यसम्भूतं फलमेवं न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रगुणान्वितां पितरां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रदेवी च श्राद्धादीनां फलप्रदां नित्यां त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावति वो भावो षष्ठौ च फलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशान्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननाम् तां सम्प्रापययुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शरोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमाप्नुयात्। नारद उवाच
स्वधा पूजा विधानं च ध्यानं स्तोत्रमहामुने श्रोतुमिच्छामि यतनेन वदवेदविदां वद नारायण उवाच ध्यानं च सवन् ब्रह्मान् वेदोक्तं सर्वमङ्गलं सर्वं जानासि कथं ज्ञातुमिच्छसि व्यक्तये शवत्कृष्णत्रयोदश्यां मघायां स्वाग्रवासरे स्वधा सम्पूज्य यतनेन तदा स्वाग्दं समाचरेत् स्वधाम्नभ्यश्च यो विप्रः स्वाग्दं कुर्यादहं मतिः न भवेत् फलपाकसत्यं स्वादस्य तत्परस्य च ब्रह्मणो मानसी कन्यां शाश्वतसुस्थिर्यौवनां पूज्यां वै पितृदेवानां श्रद्धानां फलदां भजे इति ध्यात्वा शिलायां वा यद्वा मङ्गले घटे ददीयात् वाद्यादिकं तस्मै मूले नेति सुतौ श्रुतम् ॐ ह्रीं श्रीं क्लीं स्वधा देव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां परमे द्विजः स्तोत्रं शर्मो मुनिश्रेष्ठो ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नरां ब्रह्मणायतकृतं पुरा श्रीनारायण उवाच स्वधोच्चारमात्रेण ते तृष्णायि भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् स्वाद्यस्य फलमाप्नोति बलेश तत्परस्य च श्राद्धकाले स्वधा स्तोत्रं यः स्मरोति समाहितः स लभते स्वाद्यसम्भूतं फलमेवं न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रगुणान्वितां पितरां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रदेवी च श्राद्धादीनां फलप्रदां नित्यां त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावति वो भावो षष्ठौ च फलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदे प्रशान्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननाम् तां सम्प्रापययुस्ते च पितरश्च प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमाप्नुयात्। नारद उवाच
श्रद्धा पूजा विधानं च ध्यानं स्तोत्रमहामुने श्रोतुमिच्छामि यतनेन वदवेदविदां वद नारायण उवाच ध्यानं च सवन् ब्रह्मान् वेदोक्तं सर्वमङ्गलं सर्वं जानासि कथं ज्ञातुमिच्छसि व्यक्तये शरत्कृष्णत्रयोदश्यां मघायां स्वाद्यवासरे श्रद्धा सम्पूज्य यतनेन तदा स्वाद्यं समाचरेत् श्रद्धां नभ्यर्च यो विप्रः स्वाद्यं कुर्यादहं मतिः न भवेत् फलपाकसत्यं स्वादस्य तत्परस्य च ब्रह्मणो मानसी कन्यां शाश्वतसुस्थिर्यौवनां पूज्यां वै पितृदेवानां श्रद्धानां बलदां भजे इति ध्यात्वा शिलायां वा यद्वा मङ्गले घटे ददीयात् वाद्यादिकं तस्मै मूले नेति सुतो श्रुतम् ॐ ह्रीं श्रीं क्लीं स्वधादेव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां परमेद्विजः स्तोत्रं शर्मो मुनिश्रेष्ठो ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नृणां ब्रह्मणायतकृतं पुरा श्रीनारायण उवाच स्वधोच्चारमात्रेण ते तृष्णायि भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् स्वाद्यस्य फलमाप्नोति बलेश तत्परस्य च श्राद्धकाले स्वधास्तोत्रं यः स्मरोति समाहितः स लभते स्वाद्यसम्भूतं फलमेवं न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रगुणान्वितां पितरां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रदेवी च श्राद्धादीनां फलप्रदां नित्यां त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावति वो भावो षष्ठौ च फलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदे प्रशान्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तस्थौ च सहसा सद्यः स्वधासाभिर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननाम् तां सम्प्रापययुस्ते च पितरश्च प्रहर्षिताः स्वधास्तोत्रमिदं पुण्यं यः शरोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमाप्नुयात्। नारद उवाच
श्रद्धा पूजा विधानं च ध्यानं स्तोत्रमहामुने श्रोतुमिच्छामि यतनेन वदवेदविदां वद नारायण उवाच ध्यानं च सवन् ब्रह्मान् वेदोक्तं सर्वमङ्गलं सर्वं जानाच कथं ज्ञातुमिच्छसि व्यक्तये शरत्कृष्णत्रयोदश्यां मघायां स्वाद्वासरे श्रद्धा सम्पूज्य यतनेन तदा स्वाद्यं समाचरेत् श्रद्धां नभ्यर्च यो विप्रः स्वाद्यं कुर्यादहं मतिः न भवेत् फलपाकसत्यं स्वादस्य तत्परस्य च ब्रह्मणो मानसी कन्यां शाश्वतसुस्थिर्यौवनां पूज्यां वै पितृदेवानां श्रद्धानां फलदां भजे इति ध्यात्वा शिलायां वा यद्वा मङ्गले घटे ददीयाथ वाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम् ॐ ह्रीं श्रीं क्लीं स्वधा देव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां परमे द्विजः स्तोत्रं शर्मो मुनिश्रेष्ठो ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नरां ब्रह्मणा यथकृतं पुरा श्रीनारायण उवाच स्वधोच्चारमात्रेण ते तृष्णायि भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् स्वाद्यस्य फलमाप्नोति बलेश तत्परस्य च श्राद्धकाले स्वधा स्तोत्रं यः स्मरोति समाहितो स लभते स्वाद्यसम्भूतं फलमेवं न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रगुणान्वितां त्वं प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्वदेवी च श्राद्धादीनां फलप्रदां नित्यां त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावति वो भावो षष्ठौ च फलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदे प्रशान्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तस्थौ च सहसा सद्यः स्वधासाभिर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननाम् तां सम्प्रापययुस्ते च पितरश्च प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शरोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमाप्नुयात्। नारद उवाच
स्वधा पूजा विधानं च ध्यानं स्तोत्रमहामुने श्रोतुमिच्छामि यतनेन वदवेदविदां वद। नारायण उवाच ध्यानं च सवन् ब्रह्मान् वेदोक्तं सर्वमङ्गलं सर्वं जानाच कथं ज्ञातुमिच्छसि व्यक्तये शरत्कृष्णत्रयोदश्यां मघायां स्वाद्वासवे स्वधा सम्पूज्य यतनेन तदा स्वाद्यं समाचरेत्। स्वधाम्नभ्यर्च यो विप्रः स्वाद्यं कुर्यादहं मतिः न भवेत् फलपाकसत्यं स्वादस्य तत्परस्य च। ब्रह्मणो मानसी कन्यां शाश्वतसुस्थिर्यौवनां पूज्यां वै पितृदेवानां श्रद्धानां फलदां भजे। इति ध्यात्वा शिलायां वा यद्वा मङ्गले घटे दद्यात् वाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम्। ॐ ह्रीं श्रीं क्लीं स्वधा देव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां परमेद्विजः। स्तोत्रं शर्मो मुनिश्रेष्ठो ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नरां ब्रह्मणायतकृतं पुरा। श्रीनारायण उवाच स्वधोच्चारमात्रेण ते तृष्णायि भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् स्वाद्यस्य फलमाप्नोति बलेश तत्परस्य च। श्राद्धकाले स्वधा स्तोत्रं यः स्मरोति समाहितः स लभते स्वाद्यसम्भूतं फलमेवं न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रगुणान्वितां पितरां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रदेवी च श्राद्धादीनां फलप्रदां नित्यां त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावति वो भावो षष्ठौ च फलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशान्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्रापययुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शरोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमाप्नुयात्। नारद उवाच
श्रद्धा पूजा विधानं च ध्यानं स्तोत्रमहामुने श्रोतुमिच्छामि यतनेन वदवेदविदां वद नारायण उवाच ध्यानं च सवन् ब्रह्मान् वेदोक्तं सर्वमङ्गलं सर्वं जानासि कथं ज्ञातुमिच्छसि व्यक्तये शरत्कृष्णत्रयोदश्यां मघायां स्वाग्रवासरे स्वधा सम्पूज्य यतनेन तदा स्वाग्रं समाचरेत् स्वधां नभ्यर्च यो विप्रः स्वाग्रं कुर्यादहं मतिः न भवेत् फलपाकसत्यं स्वाद्रस्य तत्परस्य च ब्रह्मणो मानसी कन्यां शाश्वतसुस्थिर्यौवनां पूज्यां वै पितृदेवानां श्रद्धानां फलदां भजे इति ध्यात्वा शिलायां वा यद्वा मङ्गले घटे दद्यात् पाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम् ॐ ह्रीं श्रीं क्लीं स्वधा देव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां परमेद्विजः स्तोत्रं शर्मो मुनिश्रेष्ठो ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नरां ब्रह्मणायतकृतं पुरा श्रीनारायण उवाच स्वधोच्चारमात्रेण ते तृष्णायि भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् स्वाद्यस्य फलमाप्नोति बलेश तत्परस्य च श्राद्धकाले स्वधा स्तोत्रं यः स्मरोति समाहितः स लभते स्वाद्यसम्भूतं फलमेवं न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः त्रियां विनीतां स लभेत् साध्वीं पुत्रगुणान्वितां पितरां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रदेवी च श्राद्धादीनां फलप्रदां नित्यां त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावति वो भावो षष्ठौ च फलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशान्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्रापययुस्ते च पितरश्च प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शरोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमाप्नुयात्। नारद उवाच
स्वधा पूजा विधानं च ध्यानं स्तोत्रमहामुने श्रोतुमिच्छामि यतनेन वदवेदविदां वद नारायण उवाच ध्यानं च सवन् ब्रह्मान् वेदोक्तं सर्वमङ्गलं सर्वं जानासि कथं ज्ञातुमिच्छसि व्यक्तये शरत्कृष्णत्रयोदश्यां मघायां स्वाग्रवासरे स्वधा सम्पूज्य यतनेन तदा स्वाग्दं समाचरेत् स्वधां नभ्यर्च यो विप्रः स्वाग्दं कुर्यादहं मतिः न भवेत् फलपाकसत्यं स्वादस्य तत्परस्य च ब्रह्मणो मानसी कन्यां शाश्वतसुस्थिर्यौवनां पूज्यां वै पितृदेवानां श्रद्धानां फलदां भजे इति ध्यात्वा शिलायां वा यथवा मङ्गले घटे ददीयाथ वाद्यादिकं तस्मै मूले नेति सुतौ श्रुतम् ॐ ह्रीं श्रीं क्लीं स्वधा देव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां परमेद्विजः स्तोत्रं शर्मो मुनिश्रेष्ठो ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नरां ब्रह्मणायतकृतं पुरा श्रीनारायण उवाच स्वधोच्चारमात्रेण ते तृष्णायि भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् स्वाद्यस्य फलमाप्नोति बलेश तत्परस्य च श्राद्धकाले स्वधा स्तोत्रं यः स्मरोति समाहितः स लभते स्वाद्यसम्भूतं फलमेवं न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रगुणान्वितां पितरां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्वदेवी च श्राद्धादीनां फलप्रदां नित्यां त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावति वो भावो षष्ठौ च फलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशान्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननाम् तां सम्प्रापययुस्ते च पितरश्च प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शरोति समाहितः सस्नातः सर्वतीर्थेषु वाञ्छितं फलमाप्नुयात्।